श्री गणेशाय नमः। श्री गणपति स्तोत्रम्। नारद उवाच, प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यं, आयुः कामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं, गजवक्त्रं चतुर्थकं, लंबोदरं पंचमं च, षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं, धूम्रवर्णं तथाष्टकं, नवमं भालचंद्रं च, दशमं तु विनायकं, एकादशं गणपतिं, द्वादशं तु गजाननम्। द्वादशीतानि नामानि त्रिसंज्ञयः पठे नरः, न च विघ्नभयं तस्य, सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं, षड्भिर्मासे फलं लभेत्, संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकटनाशनम् श्री गणपति स्तोत्रम्।